व्यासस्य परिवारस्य इयं यात्रा प्रायशः वर्षत्रयात् प्राक् एव समारब्धा अस्ति, यत्र सर्वाणि शास्त्राणि आधारीकृत्य व्याख्यानानि जातानि। पुनश्च इदानीम् आधुनिककाव्यानाम् उपरि चर्चा चलति। इतः पूर्वं प्राचीनकाव्यानाम् उपरि चर्चा प्रचलति। तत्र भारतलब्धप्रतिष्ठाः यशस्विनः तलस्पर्शिनः विद्वांसः समागत्य अत्र स्वकीयं मतं पोषयन्ति। इदानीं 20शतया एव ये गवेषकाः सन्ति, संस्कृतसाहित्यक्षेत्रे उदीयमानाः युवानः सन्ति। केषु केषु स्थलेषु ते गवेषणं करिष्यन्ति, येन संस्कृतमातुश्च उपकारः स्यात्, सामाजिकाः उपकृताः भविष्यन्ति। तदर्थमेव अद्य तु अस्माभिः अस्मिन् क्रमे 870तम व्याख्यानम् आयोज्यते। अस्य विषयः अस्ति एकः नवीनविषयः, नवीन केरलीय संस्कृत कवि कोट्टूर् उस्नी नम्पुति रिपाट् कृत काव्येषु गवेषणाधारा। वस्तुतः अस्माकं भारतवर्षे बहूनां संस्कृत काव्यानां रचनम् अजायत, जायते, भविष्यति च। तत्र अर्वाचीन विषयस्य बालविज्ञान, बाल रसायनशास्त्र, ज्ञानशास्त्र, मानसे नित्य नूतनं भवति। इदानीमपि संस्कृतस्य एव आवश्यकता वर्तते इति सर्वे आकलयिष्यन्ति। विगतदिवसे केन्द्रीय संस्कृत विश्वविद्यालयस्य समापनान्त जातः, तत्र कुलपतिभिः सम्यक्तया एव एकस्य विषयस्य उपस्थापनं कृतम्। नवीनविषयाणां योजनं संस्कृतसाहित्ये अस्ति न वा? तदर्थमेव संस्कृतेन सह विज्ञानस्य, संस्कृतः नाम लॉ इत्यस्य, संस्कृतेन सह मैनेजमेंट शास्त्रस्य एतेषां विषये अपि इदानीम् अध्यापनं प्रचलिष्यति इति तैः उक्तम्। सानन्दमपि अस्माकं ये मन्त्रैः संस्कृतस्य विकासकालः समागतः इदानीं। प्राचीन संस्कृते इमे विषयाः चर्चिताः इति स्म, वयमपि तथैव वदामः। तथा इदानीमपि नवीनतया एव शास्त्राणां प्रयोगः क्रियते। यथा पंचतन्त्रम् उररीकृत्य नीतिशास्त्रम्, अतएव एजुकेशन मध्ये एतत् आगमिष्यति। समाजस्य परिवर्तनाय नीतिशास्त्राणाम् आवश्यकता वर्तते। अतएव विषयेषु संयोजिताः सन्तः कथं तावत् तेषाम् एव उपस्थापनं करिष्यति। तदर्थमपि चर्चा भविष्यति। यत्र यत्र विभिन्न भाषासु नाटकानि रचितानि सन्ति, तेषां नाटकानाम् अनुवादः भविष्यति। तत्र सामाजिक व्यवस्था, तत्र तु आर्थिक व्यवस्था जायते, ताम् आनीय संस्कृतकवयः एव लिखिष्यति। अनेनैव प्रकारेण नवीनयुगस्य प्रारम्भः भविष्यति। अतएव संस्कृतस्य कालः इदानीमेव प्रचलति, अनेन प्रमाणितो स्यात्। अतएव तादृशीं मतिं, तादृशं विचारमुररीकृत्य अस्माकं ज्ञानगङ्गायाः यात्रा प्रचलति, अयं प्रवाहः प्रचलति। अतएव अस्मिन् क्रमे अस्माभिः सह अद्य तु डॉक्टर पार्वती महोदया इत्यपि ते केरलदेशीयाः सन्ति, तासां विषये परिचयः एव प्रदास्यते प्रशांत कुमार महिला महोदयेन। एव इदानीम् अहम् अनुरुन्धे अस्माभिः सह भारतस्य प्रायशः बहवः विद्वांसः, बहवः आलङ्कारिकाः एव संयुक्ताः सन्ति। अहं तु पश्यामि पूर्णचन्द्र महोदय हरियाणातः, राजस्थानतः, एवं पुनश्च गतिकृष्ण महोदय झारखण्डतः, अस्माकं मित्रवर्याः एव धर्मानंद राउत महोदयाः, प्रोफेसर लाल बहादुर शास्त्री संस्कृत विश्वविद्यालयस्य, नारायण नमूदरी महोदयस्य केरलतः, रुणिमा शर्मा महोदय आसामतः, अन्येपि सन्ति, कोलकातातः विद्वांसः सन्ति। आगच्छन्तु इदानीं तु पर्यालोचयामः। दुर्गाशरणरथ महोदयाः एव मङ्गलाचरणं करिष्यन्ति, अस्माकं नान्दीवाक्यम् उपस्थापयिष्यन्ति, कार्यक्रमस्य प्रारम्भं करिष्यन्ति। दुर्गाशरणरथ महोदयाः सम्प्रार्थयन्ति वैदिकं मङ्गलवाक्यमेव स्थापयन्तु। दुर्गाशरणरथ महोदयाः। श्री गुरुभ्यो नमः। हरिः ओम्।
या ते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा सक्षा सखेभ्यो हविषस्वधावस्वयं योजस्वतन्वं वृधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम स नो विश्वानि हवनानि जोषद विश्वसम्भूरवसे साधुकर्मा विश्वकर्मन् हविषावावृधानस्वयं योजस्व पृथिवीमुतद्याम् मुह्यन्त्वन्ये अभितः सपत्ना इहास्माकं मघवासूरिरस्तु विश्वकर्मन् हविषावर्धनेन त्रातारमिन्द्रमकृणोरयोध्याम् तस्मै विषस्समो नमन्तपूर्वीरयमुग्रो विहव्यो यथा सत हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। मान्यः महर्षि वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अंगभूतस्य अर्वाचीन काव्य गवेषणाधारा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतवर्षस्य भारतमातुः योग्यतमः पुत्रः येषाम् आशीर्वचनेन अयं कार्यक्रमः प्रचलति तेषाम् आदौ कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि, तेषां चरणयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति अत्र अस्माभिः सह ये संयुक्ताः सन्ति आनुष्ठानिकरूपेण जे अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति कविता माध्यमेन कविता व्याजेन। तेषां काचित् विशिष्टा शैली वर्तते। स्वयं वाग्देवी येषां कंठे सदैव निवसति ते भवन्ति अपि अस्माकं समेषां गुरवः प्रातस्मरणीयाः। साहित्यशास्त्रेषु कृतभूरि परिश्रमाः आलङ्कारिकाः प्रसिद्धाः। न केवलं साहित्यशास्त्रे वेदादिशास्त्रेषु तेषाम् अबाधा गतिः वर्तते। ते भवन्ति प्रमोदचन्द्र मिश्र महोदयाः जे आनुष्ठानिकरूपेण अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं करिष्यन्ति। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। कार्यक्रमस्य प्रारम्भे तेषां स्वागतं करोमि। भवन्तः जानन्ति अत्र ये भवन्ति समन्वयकाः ते अस्माकं समेषां परिचिताः। मम ज्येष्ठ भ्रातृकल्पाः बुद्धेश्वर षडङ्गी महोदयाः भारतवर्षे के कुत्र कस्मिन् विषये संस्कृतं नीत्वा चर्चां करोति चर्चां कुर्वन्ति, कस्मिन् विषये कस्मिन् राज्ये किं किं कार्यं भवति, अस्मिन् विषये तेषां समयः अतिवाहितो भवति। इति हेतोः ते छात्राणां कृते दत्तप्राणाः सन्ति। छात्राणां कथम् उपकारः भविष्यति, छात्राः कथं नूतनं विषयं जानीयुः, अस्मिन् विषये ते सदैव जतमानाः भवन्ति। इति हेतोः ते मनोरथेन भारतवर्षस्य कोणानुकोणं भ्रमन्ति। इदानीं वयं तत्र दक्षिणभारतं प्रति गच्छामः। तत्र दक्षिणभारते संस्कृतसाहित्यं नीत्वा किं किं कार्यं भवति एतत् सर्वं मनसि निधाय ते छात्राणां कृते अद्य एकं नूतनं विषयं स्थिरीकृतवन्तः। अग्रे अहं सूचयिष्यामि। इति हेतोः एतादृशानां महनीयानाम् अस्माकं समन्वयकवर्याणां कृते कार्यक्रमस्य प्रारम्भे अहं साधुवादं धन्यवादं कृतज्ञतां च विनिवेदयामि।
अत्र तेषाम् अभिवन्दनं च करोमि। भवन्तः श्रुतवन्तः अद्य अस्माकम् आधारपुरुषरूपेण याः विराजन्ते ताः भवन्ति डॉक्टर पार्वती केपी महोदयाः। महोदयाः इदानीं केरलप्रदेशे मन्नम्पट्टाख्य स्थाने अवस्थितस्य श्रीकृष्णपुरं भीटी भट्टत्रिपाद महाविद्यालये संस्कृत विभागे कार्यरताः सन्ति। इतः पूर्वं श्री शंकर विद्यापीठम महाविद्यालये कार्यं कृतवत्यः। महोदयानां साहित्यशास्त्रे ज्ञानं वर्तते। महोदयानां and semantics a linguistic approach इदानीं पुस्तकाकारेण प्रकाशितमस्ति। एतदतिरिक्तं मुद्रा ट्रेडिशन ऑफ वैदिक रिसाइटेशन इन केरला विषयकं तत्र शोध प्रबन्धस्य प्रकाशनं महोदयाभिः डिसिप्लिनरी एनालिसिस एवं इत्याख्यं प्रोजेक्ट इत्यस्य उपरि महोदयाः कार्यं कृतवत्यः। पुनश्च महोदयाः शंकराचार्य यूनिवर्सिटी ऑफ संस्कृत इत्यतः साहित्यशास्त्रे स्नातकोत्तरम् उपाधिं प्राप्तवत्यः। इति हेतु साहित्यशास्त्रे महोदयानां अबाधा गति वर्तते। तासाम् अद्य आलोच्य विषयः वर्तते नवीन केरलीय संस्कृत कविषु ओट्टोरोणि नम्बूद्रिपाद महोदयस्य योगदानम्। अर्थात् तत्र केरल प्रदेशे ये तावत् संस्कृत कवयः सन्ति, संस्कृतं प्रति येषां योगदानं वर्तते, तेषु एतेषां कवीनां किं योगदानं वर्तते अस्मिन् विषये ताः अद्य अत्र आलोचयिष्यन्ति। इति हेतुः व्यासश्री परिवार पक्षतः तासाम् अत्र कार्यक्रमस्य प्रारम्भे अहं साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि, अपि च तासाम् अभिवन्दनं करोमि। पुनश्च अत्र अस्माभिः सह ये संयोजिताः सन्ति भवन्तः श्रुतवन्तः अस्माकम् अनुजकल्पाः दुर्गाशरणरथ महोदयाः इमे शृङ्गेरीतः संयोजिताः भवन्ति। प्रति रविवासरं कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं ते वैदिकमङ्गलाचरणं कृतवन्तः। इति हेतुः व्यासश्री परिवार पक्षतः तेषामपि अहम् अत्र स्वागतं करोमि। पुनश्च यथा भवन्तः श्रुतवन्तः अस्माभिः सह अस्माकं नियमित श्रोतारूपेण उपस्थिताः सन्ति श्री ललिताराणी महोदयाः तिरुपति संस्कृत विश्वविद्यालयात्। पुनश्च अस्माकं लाल बहादुर शास्त्री संस्कृत विश्वविद्यालयात् अद्य संयोजिताः सन्ति धर्मेन्द्र राउत महोदयः, गंगाधर विश्वविद्यालय महोदयः। पुनश्च अत्र झारखण्डतः अनुजकल्पाः गतिकृष्ण पाणिग्राही महोदयः, तत्र केरलतः नारायणन नम्बूदिरी महोदयः। पुनश्च हरियाणातः संयोजिताः सन्ति पूर्णचन्द्र उपाध्याय महोदयः। अस्माकं मातृकल्पाः सावित्री सत्पथी महोदयाः अपि अस्माभिः सह संयोजिताः सन्ति। एतदतिरिक्तम् अस्माकं रायगंज विश्वविद्यालयस्य संस्कृत विभागस्य विभागीय प्रमुखाः अतनु आढ्य महोदयाः। पुनश्च बहवः शोधछात्राः अत्र संयोजिताः सन्ति। सर्वेभ्यः अत्र उपस्थितेभ्यः अहम् आदौ स्वागतं करोमि। औपचारिकरूपेण स्वागतं करिष्यन्ति अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः। इदानीम् अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः अनुरुध्यन्ते अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतं कुर्वन्तु, अपि च प्रस्तावनाम् उपस्थापयन्तु इति आचार्याः। चतुर्मुख मुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परम वंदनीयाः अध्यक्षपादाः उपस्थिताः सर्वे विद्वद्वरेण्याः अस्माकं परमं सौभाग्यम् अपूर्वोऽयं कश्चित् कार्यक्रमः प्रति रविवासरं यथाकालं विधीयते।
व्यासश्री परिवार पक्षतः अद्य व्यासश्री परिवार प्रायोजितस्य अर्वाचीन काव्य गवेषणस्य शतकाव्य व्याख्यानस्य द्वितीयार्धस्य 870तमः भागः। अस्मिन् भागे वयं केरल प्रदेशं यास्यामः। तत्र कीदृशी संस्कृत काव्य सुषमा वर्तते तदेव श्रोष्यामः, ज्ञास्यामः, नन्दिष्यामश्च। एवं भूतोऽयम् अपूर्वः कार्यक्रमः यस्य अध्यक्षतां कुर्वन्ति विश्वप्रसिद्धाः संस्कृतवाग्मिनः, येषां विषये आभाणकं विश्वप्रसिद्धं वर्तते। हरे कृष्ण समो वाग्मी न भूतो न भविष्यति इति आभाणकं प्रसिद्धं। वयं सर्वे उत्कण्ठिताः तेषां कण्ठतः किञ्चित् श्रोतुम्। अतः आदौ तेषां स्वागतं सुस्वागतं व्याहरामः। येषां कण्ठतटात् किञ्चित् श्रोतुं सर्वे समुत्सुकाः। स्वागतं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। जानन्ति भवन्तः अस्माकम् अयं यः रविवासरीयः कार्यक्रमः। अस्मिन् कार्यक्रमे वयं केरलदेशं प्रति गच्छामः। तत्र उट्टूर् उन्नी नम्पुतिरिप्पाट् महोदयाः संस्कृत कवयः, तेषां कीदृशं योगदानं तदेव वयं श्रोष्यामः। अस्मिन् प्रसंगे अहं स्मरामि एकस्य संस्कृत कविसम्मेलनस्य वचनम्। एकस्मिन् कविसम्मेलने कश्चित् केरलीयः कविः आसीत्। सर्वे स्वकीयं परिचयं प्रदत्तवन्तः, स्वकीय प्रदेशस्य महिमानम् अपि उक्तवन्तः। यदा तेषां वारः समायातः ते प्रोक्तवन्तः, अस्ति प्रशस्तादिशि दक्षिणस्यां समस्त सौन्दर्य विलास भूमि केरर्द्रुमेल्लाडित केरलाख्य सृष्टिर्विशिष्टा जगदीश्वरस्य। अतः जगदीश्वरस्य विशिष्टा सृष्टिः केरल भूमिः, यत्र आदि शंकराचार्यः आसीत्। अस्माकं सर्वेषां वन्दनीयः आचार्य प्रवरः तया भूम्या सह अस्माकं सम्पर्कः अद्य आगच्छति। अत्र मुख्या पार्वती केपी नाम्न्यः विदुष्यः, तासामपि वयं स्वागतं कुर्मः। पार्वती केपी नाम्न्योया विदुष्य केरल प्रभाः, तासां सुस्वागतं कुर्वे व्यासश्री ज्ञान मंडपे। अस्मिन् व्यासश्री ज्ञान मंडपे तासां वयं स्वागतं कुर्मः। अयं ज्ञान मंडपः अस्माकं सर्वेषां ज्ञान वृद्धि भवति। आधुनिके काले के संस्कृत कवयः कुत्र समग्र भारत धरणीं मंडयन्ति तदेव ज्ञातुं शक्नुमः अस्य कार्यक्रमस्य माध्यमेन। अतः एवं भूतः यः मनोहरः कार्यक्रमः तस्य कारणभूताः अस्माकं समन्वयक महोदयाः बुद्धेश्वर षडङ्गिनः। तेषां वयमपि स्वागतं व्याहरामः। अस्मिन् कार्यक्रमे जे निरन्तरं प्रतिक्षणं चिन्तयन्ति आगामि रविवासरे किं भविष्यति, कया भूम्या सह अस्माकं सम्पर्कः साधितः स्यात्, के विद्वांसः कस्मिन् विषये वदिष्यन्ति, एवं व्यासश्री सुषमा परिवृद्ध्यर्थं जे निरन्तरं यतन्ते तेषां वयं स्वागतं कुर्मः। व्यासश्री सुषमा वृद्ध्यै जे यतन्ते प्रतिक्षणं स्वच्छाहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। अस्मिन् कार्यक्रमे संयोजनं कुर्वन्ति आचार्याः प्रशांत कुमार महला महोदयाः। सर्वदा ते नवीने विषये
संयुक्ताः भवन्ति। यतः प्रति रविवासरं नवीनः कार्यक्रमः, नवीनः आलोचकः, नवीनोऽपि विषयः। एवं भूते नवीने कार्यक्रमे संयोजना विधानं तु क्लेशकरं भवति। तथापि जे धैर्येण अस्माभिः सह स्थित्वा संयोजनां कुर्वन्ति तेषां वयं स्वागतं कुर्मः। श्री प्रशांत कुमाराजे महलाजोजकोत्तमः तेषां सुस्वागतं कुर्वे सभा मध्ये सहर्षकम्। अस्तु नाम एवं भूतः कार्यक्रमः यत्र प्रतिक्षणं विद्वांसः वर्धन्ते श्रोतुं द्रष्टुं ज्ञातुं च। एवं भूतः समग्र भारतवर्षस्य विद्वांसः अद्य अस्मिन् क्षणे अस्माभिः सह संयुक्ताः सन्ति। तेषां वयं स्वागतं कुर्मः। तेषां समागमेन अयं कार्यक्रमः महनीयतां धत्ते। अयि काव्य विचार पुंगवा विबुधा जे सदसीह संगतः सुधियांसुरवग विवेकिनां भवतां स्वागतमत्र सादरम्। सुरवग विवेकिनः इमे, अतः भवतां सर्वेषाम् अयि आचार्याः वयं स्वागतं कुर्मः। अयि काव्य विचार कोविदा विबुधा जे सदसीह संगतः सुधियांसुरवग विवेकिनां भवतां स्वागतमत्र सादरम्। जयतु भारतम्, जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवतां स्वागतवचनेन अत्र उपस्थिताः सर्वे मन्त्रमुग्धाः, आनन्दिताः, प्रफुल्लिताः, पंफुल्लिताश्च इति हेतोः भवतां यं स्वागत वचनं वयं सर्वदा एव अनुसरामः, यत्नं कुर्मः इति हेतोः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति अस्माकं कार्यक्रमस्य सभापतयः अस्माकं समेषां प्रातस्मरणीयाः गुरवः भवन्ति आचार्य हरेकृष्ण सत्पथी महोदयाः। मन्ये अद्य महोदयाः संयोजिताः न सन्ति कार्यवशात्। तर्हि इदानीं वयम् अग्रे गच्छामः। प्रकृतमवसरामः यदा अस्माकं सभापतयः आगमिष्यन्ति ते अस्माकं समेषां कृते आशीर्वचनं दास्यन्ति। तर्हि आगच्छन्तु, वयं विषयम् अनुसरामः। अद्य अस्माकं विषयः वर्तते नवीन केरलीय संस्कृत कविषु ओट्टरवणि नम्बूद्रिपाट् महोदयस्य योगदानम्। एतत् विषयम् उपस्थापयितुम् अस्माभिः सह याः संयुक्ताः सन्ति, संयोजिताः सन्ति, ताः भवन्ति डॉक्टर पार्वती केपी महोदयाः। इदानीं महोदयाः अनुरुध्यन्ते भवत्यः भवतीनां विषयम् उपस्थापयन्तु इति। आचार्याः। नमस्ते। वाणी आयाति खलु? आयाति नमसभाये सभापतिभ्यश्च प्रथमं तावत् एतादृश रीत्या कृत सम्मेलने संस्कृत भाषा कोविदानां समूहे यत्किञ्चित् वक्तुम् अवसरं प्रदत्तेभ्यः सर्वेभ्यः मम प्रणामः। तावत् विषयप्रवेशं करोमि। प्रथमम् अत्र मम विषयः ओटूर् उन्निनम्बूदिरिप्पाड् महाभागस्य योगदानम्। ओटूर् उन्निनम्बूदिरिप्पाड् महाभागः केरलीय संस्कृत कविषु अग्रेसराः काव्यानन्दलहर्यां मग्नाः अतीन्द्रियज्ञाः प्राज्ञा ऋषयः भवन्ति। बिल्वमङ्गलं स्वामियार्
मेल्पत्तूर् नारायण भट्टपाद पून्दानं रामपाणिवाद मानविक्रम चेत्येवमादयः संस्कृतभाषायाः तत्र विद्यमानानां बहुविध शास्त्रविषयाणां चिन्तने परिपालने सायान्ति। केरलदेशीयाः बहवः जनाः निष्णाताः तत्त्वज्ञाश्च आसन्निति चरित्राद् अवगन्तुं शक्यते। गणित ज्योतिषशास्त्रादिविषयेषु मीमांसादिदर्शनेषु च केरलीया प्रस्फुटा काचन परम्परा एव आसीत्। काव्यरचनाविषये चेत् तत्रापि विशिष्टादरं प्रतिष्ठां च समुपलब्धाः भवन्ति। रविवर्मकुलशेखरः, राघवानन्द, शङ्करकवि, सुकुमारकवि, वासुदेवभट्टतिरि चेत्यादयः। प्राचीनानाम् एतेषां परम्परा संस्कृतलोके भारतस्य कविप्रवराणां भूमिकायां च नितरां शोभते। 19वीं शताब्दीयाश्च बहवः संस्कृतकाव्यरचयितारः केरलदेशे जन्म सम्प्राप्ता बभूवुः। तेषां मध्ये के.एन्. एळुत्तच्चन् महाभागाः, सी देवस्या महाभागाः, पण्डितरत्नं के.पी. नारायणपिषारोडि महाभागाः, ओटूर् उन्नि नम्बूतिरिपाड् महाभागाश्चेति बहवः प्राज्ञाः आसन्। तत्र तत्र यत्किमपि स्वनः तत्र आयाति। गोविन्द महोदयः अन्म्यूट् करोतु इति। आमामस्तु भवत्या सारयन्तु अग्रे किमपि वयं म्यूट् करिष्यामः। के.एन्. एळुत्तच्चन् महाभागाः केरलोदयम् इति सुप्रथितस्य चरित्रमहाकाव्यस्य रचनया न केवलं सहृदयहृदयेषु परन्तु चरित्रान्वेषिणां मनसि अपि प्रतिष्ठां प्रापोत्। केरलोदयमिति प्रथितं महाकाव्यं केरलचरित्रस्य अवतरणेन, परशुरामकथायाः प्रतिपादनेन च केरलदेशस्य चरित्र अपग्रथन अवसरेषु उपयुक्तम् अभवत्। पी.सी. देवस्य महाभागेन विरचितं क्रिस्तुभागवतमिति प्रसिद्धं महाकाव्यं येषुदेवचरितमधिकृत्य संस्कृतभाषायाम् इदं प्रथमतया प्रस्तुतं महाकाव्यं भवति। एते महाशयाः काव्यस्य रचनया लोकप्रशस्तश्च अभूत्। के.पी. नारायणपिषारोडि महाशयाः तावत् कैरल्याः समूहे ललितचाटुभाषणैः मातृभाषान्तरीकरणैश्च संस्कृतभाषां द्राक्षारसवन्मधुरां चकार। अत्र अप्रस्तुताः इतोपि महान्तः क्रान्तप्रज्ञाः कवयः केरलदेशे आसन्। समयक्लेशेन प्रकरणसंक्षेपाय च तेषां प्रस्तुतिः न क्रियते। अथ विषयप्रवेशं कर्तुम् इच्छामि। पूर्वोक्त कविप्रवरेभ्यः अत्यन्तं विभिन्नः भवति काव्यकौस्तुभं श्री ओटूर् उन्नि नम्बूतिरिपाड् महाभागः। महाभागस्य भिन्नत्वं च केवल भक्ति अधिष्ठितं भवति। श्रीकृष्णभक्त्याः प्रभावेन स महाशयः योगीश्वराणाम् अवस्थां सम्प्राप्तवान्। भक्ति आनन्दलहर्यां मग्नस्य तस्य मूर्छावस्थायाम् अनर्गला काचन वाणी समायाति। सा एव कवितारूपेण अस्माकं द्राक्षारसपानम् आवहतीति वक्तुं शक्यते। संस्कृतभाषायाम् एवं कैरल्यां च अनर्गलप्रवाहरूपेण निसर्गसुन्दरेण च प्रसृता ओटूर् महाशयस्य वाणी अपारे काव्यसंसारे विशाखातारवत् सर्वदा
सर्वथा शोभते। संस्कृत भाषा कविषु तस्य योगदानम् एवं तस्य महायोगिवर्यस्य जीवितचरित्रम् अधिकृत्य च यत्किञ्चित् अद्य वक्तुमुत्सहे। परन्तु प्रथममेव वक्तव्यमस्ति यद्यद् मया तं योगीश्वरम् अधिकृत्य उच्यते तत् सर्वमपि भक्तिसागराद् धृतं सैकतलवमेव। वाचामगोचरं महानुभावस्य भक्तिनिर्भरं जीवितम् अधिकृत्य वक्तुमहम् अशक्ता भवामि। तथापि लोकमर्यादया यत् किञ्चित् प्रस्तूयते। काव्यसंसारे केरलदेशे च स्वजन्मना काव्यसंसारं केरलदेशं च स्वजन्मना वाण्या च समलङ्कृतं महान्तमेनं विद्वांसम् अधिकृत्य प्रस्तौतुं प्रसङ्गं दत्तेभ्यः सर्वेभ्यः कार्यकर्तृभ्यः मम प्रणामानि। कार्यक्रमेऽस्मिन् मां निमन्त्रयन् अनुग्रहं कृतवान् श्रीनारायण महाभागाः, तस्मै नमः। तदनन्तरं ओटूर् महाशयस्य जीवितलेखां समवगन्तुं साहाय्यं कृतवद्भ्यः ज्येष्ठसोदरं श्री केरळकुमारं सादरं नौमि। एवञ्च कानिपयूर् स्मारक ग्रन्थशालायाः नेतारं श्री परमेश्वर महाभागं, तत्र कार्यकर्तारं गिरीश महाभागं च स्मरामि। ഒറ്റപ്പാലം ശ്രീരാമകൃഷ്ണാശ്രമस्य अध्यक्षं श्री कैवल्यानन्द योगिवर्यं च अत्र नमामि। ओटूर् महाशयस्य अपत्यतुल्यं सोदरसूनुं श्री ओटूर् नारायणन् नम्बूदिरिपाड् महाभागाय च मम नमोवाकः कर्तज्ञं च अत्र प्रस्तौमि। अथ विषयप्रवेशः। केरलेषु निलानदीतीरस्थं ഒറ്റപ്പാലमिति प्रथिते देशे मायन्नूर् इति नाम्ना प्रख्याते ग्रामे सः ओटूर् मुखे गृहे जनिमलभत। वेदपण्डितः ओटूर् नारायणन् नम्बूदिरिपाड् महाभागाः श्रीदेवी अन्तर्जनं च तस्य पितरौ। 4,900 क्रिस्तुवर्षे मे मासे 9 दिने स्मर्यपुरुषः समजायत। सुब्रह्मण्य इति पितृभ्यां दत्तं नामधेयम्। परमकारुणिकः वेदविद्यापारङ्गतश्च आसीत् तस्य पिता। तस्य मातरि कृष्णभक्तिः कवितासौरभं च मिलित्वा न्यवसताम्। पित्रोः सविशेषलालनया प्रवर्धमानस्य तस्य अग्रसुतस्य शरीरं बाल्ये एव रोगग्रस्तम् अभवत्। बाल्ये एव विद्यालयगमनाय अशक्तः सः स्वगृहे उषित्वा विद्याम् अशिक्षितवान्। तत्कालादारभ्यैव श्रीरामकृष्णपरमहंसकथाम् अनुवर्त्य सः रामकृष्णभक्तः अभवत्। तत्पूर्वमेव श्रीकृष्णपरमात्मनि अर्पितमनाः उन्निनम्बूदिरिपाड् महाभागाः कृष्णप्रेमकथानुगायी आसीत्। रामकृष्णभक्त्या उद्दीप्तः सः शारदाम्बां द्रष्टुम् उद्दिश्य बेलूर्मठं गत्वा परिश्रमम् अकरोत्। विधिवैपरीत्येन देवीं द्रष्टुम् अशक्तोऽभूत्। तदनन्तरं प्रत्यागत्य सः गुरुकुलसम्प्रदायेन संस्कृताभ्यसनाय PC सुब्बरामपट्टमहोदयं प्राप्तवान्। आङ्ग्लभाषां च तस्मात् स्वीकृतवान्। कालान्तरेण भागवताचार्यं नामसिद्धं श्री पल्पाकर दामोदराख्यं द्विजं सम्प्राप्य तस्माद् उपदेशं स्वीचकार। पश्चात् दामोदर शिष्य इति स महाशयः प्रथितोऽभूत्। एवं जीवनविषये किञ्चिदुक्त्वा स्मर्यपुरुषस्य कवितापाटवम् अधिकृत्य वच्मि। ओटूर् महाशयः
कैरली गैर्वाणी रचनया उभय कवीश्वर इति कवि सार्वभौमये सर्वथा प्रख्यापितम्। संस्कृत भाषायाम् आचार्यवर्येण विरचितानि काव्यतल्लजानि रसमाधुरी, श्रीरामकृष्णकर्णामृतम्, राधाकृष्णरसायनम्, अघोरमणि, श्रीभगवानुवाच, मातृपूजा, श्रीरामकृष्णसुप्रभातम् इत्येवमादयो भवन्ति। एषु राधाकृष्णरसायनम् इति नाम ग्रन्थतल्लजं राष्ट्रपतिपुरस्कारेण सम्मानितम्। श्रीभगवानुवाच इति ग्रन्थतल्लजं तावत् केरळ साहित्य अकादमी पुरस्कारेण च सम्मानितम् इति अवगन्तव्यम्। एवञ्च महाशयेन विरचिताः श्लोकतल्लजाः काव्यतल्लजाश्च सम्मिल्य श्रीरामकृष्णीयं कृष्णीयम् इति विभागद्वयेन श्रीरामकृष्णाश्रमम् ओट्टपालम देशे वर्तमान श्रीरामकृष्णाश्रमात् प्रसिद्धीकृतम्। प्रथमभागे श्रीरामकृष्ण परमहंस स्तुतिपराः काव्यतल्लजाः समाहृताः। द्वितीय भागे तु नन्दकिशोरस्य श्रीकृष्ण परमात्मनः स्तुतिपूर्वकाः कृतयः समाहृताः। ओट्टूर् महाशयस्य रचनायाः सौष्ठवमधिकृत्य पण्डिताग्रेसरैः बहुधा वर्णितम्। भक्तिमय सान्द्रानन्दझरी गैर्वाणी ब्रह्मतेजस्विनः तस्य मुखात् अनर्गलं प्रवहतीति सर्वैः सुविदितमासीत्। श्रीरामकृष्ण परमहंसस्य शिष्याग्रेसरात् निर्मलानन्द महाराजात् मन्त्रदीक्षां स्वीकृतः आसीत् नैष्ठिक ब्रह्मचारी अस्माकं कथापुरुषः। तस्मादेव सः आश्रमवासी च आसीत्। तत्कालादारभ्येव काव्यरचनायाः स्पन्दः यदा आयाति तदा स महापुरुषः आनन्दसागरे मग्नो भूत्वा इतस्ततः धावन्नासीत्। अनन्तरं काव्यवाणी यदा वैखरीरूपेण बहिस्फुरति तदैव सः स्वयमेव सर्वमालिख्य स्वस्थः समजायत, अथवा शिष्यमाहूय आलेखितुं निर्दिश्य एव स्वास्थ्यम् अनुभूयत इत्यपि श्रूयते। तत्र कृष्णभक्तिरेका एव विषयत्वेन तेन स्वीकृता। अन्यः कोऽपि विषयः तस्य मनसि लाञ्छनमपि न करोत् इति अस्य काव्यस्य वैशिष्ट्यमप्यस्ति। उक्तञ्च महाकविना अक्कित्तम् अच्युतन् नम्बूदिरि महाभागेन। यदि मेल्पत्तूर् महाशयः, मेल्पत्तूर् नारायण भट्टतिरि महाभागः एनां कवितां पश्यति चेत् कवीश्वरमेनं बले सम्यक् इत्युक्त्वा प्रशंसयेत् इति। महाकवि वल्लत्तोळ् महाशयस्तु पून्तानस्य पुनर्जन्म एव एष भागवतोत्तमः इत्युक्तवान्। आत्मवञ्चनम् इति प्रथिते पुलके विरचितः कश्चन श्लोकः अत्र मया प्रस्तूयते। सूक्ष्मात् सूक्ष्मतरो निरादिनिधनो वृद्धिक्षया वर्जितः साक्षीति प्रथितः स्वयं विलसितः कश्चित् प्रदीपोत्तमः धर्माधर्मपथौ प्रकाश्य विशदं देदीप्यते मानसे किं त्वक्ष्णोर्युगलं विधाय तमहं निह्नोतुमेवोत्सहे। अत्र श्रीकृष्ण परमात्मनः तच्चैतन्यस्य अद्वैत
सिद्धान्तस्य सर्वतत्त्वमादाय श्लोकेऽस्मिन् तेन सङ्गृहीतम्। अहं तं प्रदीपोत्तमम् अक्ष्णोर्युगलं पिधाय निह्नोतुमेव उत्सहे न द्रष्टुमुत्सहे इति स्वावस्थां श्लोकेऽस्मिन् सः विवृणोति। स कीदृशः? श्रीकृष्ण परमात्मा सर्वदा धर्माधर्मपथौ प्रकाश्य मानसे देदीप्यते, परन्तु अहं तावत् मम अक्ष्णोर्युगलं पिधाय अक्ष्णोर्युगलम् आच्छाद्य निह्नोतुमेव तं श्रीकृष्ण परमात्मनं तेजस्विनं निह्नोतुमेव उत्सहे इति कृष्ण भक्तेः परां काष्ठाम् अत्र श्लोकरूपेण तेन प्रस्तुतम्। एतत् वेदान्त तत्त्व समुद्घाटनम् इति चेत् त्रिमूर्तिरिति प्रथिते काव्यतल्लजे तस्य श्लोकः रामणीयकत्वेन विराजते। पश्यतु। चारं चारं यामुने रम्यतीरे पोषं पोषं गोधनं धन्य धन्यं गायं गायं वेणुना मञ्जुगीतं खेलं खेलं मोदते नन्दसूनुः। श्लोकस्यास्य माधुर्यं न केवलं श्रोत्रपेयं परन्तु भक्तिरसायनस्य परमां कोटिमादातुम् अनुभवितुं च सहृदयान् प्रेरयति। अत्र चारं चारं यामुने रम्यतीरे इत्यत्र अनुप्रासाद्य अलङ्काराणां प्रयोगः भक्तिरसाविरोधी भूत्वा काव्यस्मिन् शोभते कारयति। तव हृतास्मि पुरैव गुणैरहं। मेल्पत्तूर् नारायण भट्टपादेन उक्तं। कुत्र? रुक्मिण्याः सन्देशश्लोके रुक्मिणी श्रीकृष्णस्य सन्देशं प्रेषयति, श्रीकृष्णाय सन्देशं प्रेषयति। तत्र तव हृदास्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना इति कृपालय पालय मामिति प्रगददे। अत्रापि अनुप्रासाद्य अलङ्काराणां प्रयोगः द्रष्टुं शक्यते। तादृशं रूपम् अत्र चारं चारं यामुने रम्यतीरे पोषं पोषं गोधनं धन्य धन्यं गायं गायं वेणुना मञ्जुगीतं खेलं खेलं मोदते नन्दसूनुः। कृष्णभक्तेः पराम् अवस्थाम् अनुभूयमानः कविः कवितां विरचितुम् उद्दिश्य यत् किञ्चिदपि न व्यरचयत्, परन्तु तस्य मनसि आनन्दानुभूतिः सकृदायाति तदा तस्मात् काचन कवितामाला प्रवहति, न तु रचना। तस्य कृते प्रवाह एव, कविता प्रवाह एव आयाति। महाकवेः अस्य महाशयस्य सोदरपुत्रः एवं वदति। प्रतिदिनं सामान्येन 50 श्लोकाः तस्मात् प्रसृताः इति। कृष्णभक्तेः अथवा रामकृष्णभक्तेः परमानन्द अनुभूतौ प्रविश्य नैष्ठिक ब्रह्मचारी स योगिवर्यः ऋषीणां पुनरद्यानां वाचमर्थोऽनुधावति इतिवत् उभयभाषा प्रयोगैः कवितामादृशानां कृते बहिः प्रवहितवान्। कवेरस्य काव्ये यत्र कुत्रापि विषयस्य पदानां वा आवर्तनविरसतापि द्रष्टुं न शक्यते। भागवत भक्त अग्रेसरः स नाममाहात्म्येनैव जीवितस्य सार्थकतां प्राप्तवान् इति वक्तुं शक्यते। स्वगुरोः
दामोदरद्विजस्य प्रमेहरोगादायातं शरीरक्लेशं भगवन्नाम जप माहात्म्येनैव समाश्वासितं काचन कथापि ओटूर्महाशयमधिकृत्य वर्तते। राधाकृष्णरसायनमिति प्रथिते ग्रन्थतल्लजे महाशयेन अग्निमीळे इति मुद्रितेन काव्यतल्लजेन प्रारभ्यते। अत्र ऋग्वेदादिसूक्तम् अग्निमीळे इति सर्वत्र अनुवर्तते। अष्टकेऽस्मिन् अष्टमश्लोकः एवं भवति। गोपीषु शृङ्गारमयोतिशीतो दैत्येषु चाङ्गारमयो भृशोष्ण द्वेधा विराजन् युगपत्सुखं च दुःखं च योराति तमग्निमीळे गोपीषु शृङ्गारमयोतिशीतो दैत्येषु चाङ्गारमयो भृशोष्ण द्वेधा विराजन् युगपत्सुखन्योरमीळे। अत्र कविः वेदान्तसारं कृष्णभक्तिं च युगपत् प्रस्तूय ललितपदसन्निवेशचारुणा वचसा सहृदयान् आवर्जयति। गोपीषु शृङ्गारमयः अतिशीतः सः दैत्येषु भृशोष्णः अंगारमयः च भवति। सः द्वेधा विराजन् युगपत् सुखं दुःखं च राति तम् अग्निम् अहम् ईळे इति श्लोकस्य आशयः। एवं ध्यानश्लोकमञ्जरीति राधाकृष्णरसायनस्य कश्चित् भागः अस्ति। तत्र भगवन्तम् एवं स्तौति। मेघश्यामतनुं तडिन्निभपदं कञ्जाभिरामे क्षणम् शङ्खाम्भोजगदादिशोभितचतुर्बाहुं प्रसन्नाननम् काञ्जीकौस्तुभमौलिनूपुरवनस्रकुण्डलैर्मण्डितं कारायां कृपयावतीर्णम् अखिल ब्रह्माण्डनाथं भजे। मेघश्यामतनुं तडिन्निभपदं कञ्जाभिरामे क्षणम्। मेघश्यामतनुं कालमेघवर्णं तडिन्निभपटं तडिन्निभ इव वस्त्र तडिन्निभ वस्त्रं धारिणं कञ्जाभिरामे क्षणं मनोहर नेत्रं शङ्खाम्भोज गदादिशोभित चतुर्बाहुं शङ्खचक्र गदादिशोभित चतुर्बाहुं प्रसन्नाननं काञ्जी कौस्तुभ मौलि नूपुर वनस्र कुण्डलैः एतादृशैः अलङ्कारैः मण्डितम् अखिल ब्रह्माण्डनाथं कारायां कृपया अवतीर्णं कारागृहे कृपातिसारेण अवतीर्णं तं कृष्णसूनुं कृष्णरूपं तं ब्रह्माण्डनाथं भजे इति श्लोकस्य आशयः। एतादृशश्लोकतल्लजैः काव्यश्रेष्ठसीमनि विराजमानं ओटूर्महाशयम् आचन्द्रतारार्ककालं सहृदयानां स्मरिष्यन्ति। अनेके पुरस्काराः अस्य महाशयस्य समुपलब्धाः, तथापि स भागवतभक्तेः अत्युत्तमां कोटिमाविष्टः। श्रीगुरुवायुपुरात् सम्प्राप्तं
काव्यकौस्तुभम् इति प्रथितं पुरस्कारमेव प्रथमगणनीयम् इति मन्यते। गुरुवायुपुरेश भक्तः सः मेल्पत्तूर् महाभागस्य पून्तानद्विजेन्द्रस्य च विभक्तेः भक्तेश्च यौगपद्यावतारः इत्यस्ति। तथा पून्तानद्विजेन्द्रः कैरल्याम् आत्मतत्त्वज्ञानादिविषयान् संगृह्य प्रोक्तवान्। एवञ्च सः यत्र पून्तानद्विजेन्द्रः यत्र समाप्तं कृत्वा विरामोक्तिरुवाच तदारभ्य ओटूर् महाशयः प्रारम्भं कृत्वा भगवद्वाणीम् उच्चैस्तरम् उद्घोषितवान्। श्रीरामकृष्ण भक्तोत्तमश्च स श्रीरामकृष्णकर्णामृतम् इति प्रथितं 10 सर्गोपेतं काव्यमपि व्यरचयत्। तञ्च 10मे सर्गे महाशयेन भक्त्युत्सुकं भावमुखे निषण्णमद्वैत भूमण्डल सार्वभौमं नानामतीनां परमिष्टदैवं तोतापुरी शिष्यमनुस्मरामि इति। एषः श्लोकः केवलम् उदाहरणरूपः। 10 सर्गपर्यन्ता एषा काव्यसरणिः प्रतिश्लोकं भिन्नविषयात्मकं भिन्नस्वरूपं च भवति। अस्य भक्तिः शारदाम्बा परिलालने अपि अत्यन्तं प्रकटिता। देवी दर्शन दुर्लभः सः अग्रेसरः दुःखमेतत् पश्चात् माता अमृतानन्दमयीं दृष्ट्वा तस्याः समीपे उषित्वा एव प्रशमितवान्। उक्तं च पूर्वमेव मया बाल्ये एव सः शारदाम्बां द्रष्टुम् उद्दिश्य बेलूर गतवान्, परन्तु तत्र रोगपीडितः सन् देवीं द्रष्टुम् अशक्तो भूत्वा प्रत्यागतवान्। ओटूर् महाशयस्य रचनासु राष्ट्रपतिपुरस्कारेण सम्मानितं ग्रन्थं भवति राधाकृष्णरसायनम्। एवं च केरळ साहित्य अकादमी पुरस्कारेण सम्मानितं ग्रन्थं भवति सम्मानितः ग्रन्थः भवति श्रीभगवानुवाच इति। ग्रन्थद्वयेऽपि श्रीकृष्णभक्त्याः परां काष्ठां द्रष्टुं शक्यते। एवं च शारदाम्बायाः भक्त्यादरेण तेन कैरल्यां विरचितं ग्रन्थतल्लजं भवति नामाम्बिका इति प्रथितं ग्रन्थतल्लजम्। एवं च श्यामसुन्दरन् एतादृश ग्रन्थतल्लजाः कैरल्यामपि तेन विरचिताः। शारदाम्बा अस्य भक्तिः शारदाम्बा परिलालने अत्यन्तं प्रकटिता आसीत्। एवं च पश्चात् माता अमृतानन्दमयीं दृष्ट्वा तस्याः समीपे उषित्वा एव सः देवीदर्शन दौर्लभ्यस्य दुःखं प्रशमितवान्। शारदाम्बायाः पुनर्जन्म एव माता अमृतानन्दमयी इति तस्य जीवितसायाह्ने रोगातुरः सः कोल्लं देशे अमृतपुर्याम् उषित्वा एव इहलोकवास समाप्तिः कृत्वा वैकुण्ठं सम्प्राप। क्रिस्त्वब्दे 1999-तमे वर्षे आगस्ट् मासे 25 दिनाङ्के इहामुष्य फलप्राप्तिः लब्ध्वा सः वैकुण्ठं गतवान्। ओटूर् महाशयम् अधिकृत्य यद्यद् मया अत्र प्रस्तुतं तत् सर्वमपि सागरादुद्धृतं सैकतशकलमिव भवति। यावत् स्थास्यन्ति गिरयः
सरितश्च महीतले तावद् ओटूर्महाशयकथा लोकेषु प्रचलिष्यति इत्येव वक्तव्यमस्ति। मृत्पाषाणैः प्रच्छन्नमेतं रत्नकौस्तुभम् अभिः अन्विष्य समृग्य च प्रत्यभिज्ञातव्यम् इति इच्छामि। आलक्कल् राधाकृष्ण महाशयेन विरचितम् ओट्टूर् उण्णिनम्बूतिरिपाड् महाशयस्य जीवनचरितम् आधारीकृत्य एष प्रबन्धः अत्र मया प्रस्तुतः। तस्मै अपि मम नमस्कारान् प्रस्तोतुम् इच्छामि इत्युक्त्वा विरमामि। नमः सभायै। धन्यवादाः आचार्याः। भवत्यः सम्यक् रूपेण ओट्टूरु महोदयानां कविप्रतिभाम् अस्माकं सविधे उपस्थापितवत्यः। आलोचना प्रसंगे तत्र केरल प्रदेशे ये तावत् कवयः सन्ति तेषां कृति विषये भवत्यः आलोचितवत्यः। पुनश्च अस्माकम् अद्य यः आलोच्य विषयः आसीत् ओट्टूरु नम्बूदिरिपाड् महोदयानां विषये। ते वस्तुतः भक्तकविः आसीत् इति भवत्यः अत्र उपस्थापितवत्यः। तेषां सर्वासु रचनासु कृष्णभक्तिः प्रधानतया परिदृश्यते। तत्र श्री भगवान् उवाच इति यत् काव्यं वर्तते तत् काव्यं केरल साहित्य अकादमी पुरस्कारेण पुरस्कृतम् अस्ति इति भवत्यः उक्तवत्यः। पुनश्च तत्र राधाकृष्ण रसायनम् इति काव्यं तत्र राष्ट्रपति पुरस्कारेण पुरस्कृतं वर्तते। ध्यान कृष्ण मंजरी भवतु अथवा तत्र यानि काव्यानि सन्ति यानि साहित्यानि सन्ति तेषां महोदयानाम् ओट्टूरु नम्बूदिरिपाड् महोदयानां तत्र सर्वत्र कृष्ण भक्ति विद्यते। अत्र नास्ति सन्देहस्य लेशः। यतोहि भवत्यः तेषां रचनातः सम्यक् उदाहरणं चारम चारम यमुना रम्य तीरे तत्र कथम अनुप्रास अलंकार विद्यते, तत्र कथम कृष्णस्य कृते भक्तिः विद्यते, अत्र विषयं बहु सम्यक् भवत्यः अत्र उपस्थापितवत्यः। इति हेतोः अनेन अस्माकं ये अत्र शोधछात्राः सन्ति, ये अत्र गवेषकाः सन्ति, ये तावत् मार्गदर्शकाः सन्ति, ते केरल प्रदेशे कथं संस्कृतस्य चर्चा भवति, केरल प्रदेशीयाः कवयः कथं कृष्ण भक्तिम् आधारीकृत्य काव्यं रचयन्ति वा किं किं विषयम् आधारीकृत्य ते काव्यं रचयन्ति अत्र अवगताः भवितुम् अर्हन्ति। इति हेतोः अस्माकं शोधछात्राणां कृते अयं विषयः महान् उपकारकः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। भवत्यः बहु समयं व्ययीकृत्य बहु श्रमं स्वीकृत्य कुतः कुतः वा कस्मात् स्थानात् तथ्यं संगृहीतवत्यः। अस्मिन् विषये अपि अत्र कृतज्ञता ज्ञापनरूपेण भवत्यः अत्र उक्तवत्यः, उपस्थापितवत्यः। इति हेतोः व्यासश्री परिवार पक्षतः भवतीनां कृते साधुवादं कृतज्ञतां विनिवेदयामि। पुनः यदा अवसरः भविष्यति तत्र केरल प्रदेशे ये तावत् अन्य कवयः सन्ति तेषां काव्यविषये वयं भवत्याः मुखकमलात् शृणुमः, श्रोष्यामः वा। अस्तु तर्हि इदानीम् अग्रे गच्छामः। व्यासश्री परिवार पक्षतः भवतीनां कृते चरणकमलयोः बहु साधुवादं कृतज्ञतां विनिवेदयामि। इदानीम् अत्र ये सर्वे उपस्थिताः सन्ति अस्माकं श्रोतारः, अस्माकं व्यासश्री परिवारस्य सदस्याः, येषाम् उपस्थिति एव अस्य कार्यक्रमस्य सफलतां अग्रे सारयति, तेषु भवन्ति अत्र अस्माकं शोधछात्रः वर्तते विश्वनाथ महतो। सः रेकॉर्डिंग प्रभृति यत् कार्यं वर्तते तत् कार्यं सम्पादयति, दिल्ली नगर्याम् अवस्थितः सन् सर्वं साधयति। पुनश्च अत्र धर्मानंद राउत महोदयाः आद्यन्तः अत्र अस्माभिः सह संयोजिताः आसन्।
तेषां कृते अपि व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। गंगाधर मेहर विश्वविद्यालयतः अत्र संयोजिताः सन्ति डॉक्टर सुनेली देई महोदयाः, ते अपि व्यासश्री परिवारस्य सदस्याः, तासां कृते अपि साधुवादं विनिवेदयामि। पुनश्च अत्र रायगंज विश्वविद्यालयात् शिवली बर्मन अस्माकं रायगंज विश्वविद्यालयस्य अतिथि अध्यापिका सा अत्र संयोजिता अस्ति। तासां कृते अपि तस्याः कृते अपि अहं साधुवादं ज्ञापयामि। पुनश्च झारखण्डतः अत्र संयोजितो अस्ति अस्माकं खनिज भ्रातृकल्पाः गतिकृष्ण पाणिग्राही महोदयाः। ते प्रातः सायं यावत् यत्र कुत्रापि कार्यक्रमः भवति, चर्चा भवति, आलोचना सत्रं चलति, तत्रैव ते योगदानं कृत्वा आत्मनः ज्ञानवर्धनस्य कारणं भवति। ते अपि अस्माकं स्वागतयोग्याः। पुनश्च अत्र हरिश्चन्द्र हृत्रुपादाः हरियाणातः अस्माभिः सह संयोजिताः सन्ति, ते अस्माकं श्रोतारः भवन्ति। तां कृते यामि। कृतज्ञतां विनिवेदयामि। भवन्तः श्रुतवन्तः अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ते कथं श्लोकव्याजेन श्लोकमाध्यमेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कृतवन्तः, अपि च प्रस्तावनाम् उपस्थापितवन्तः। ते अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः, तेषामपि चरणकमलयोः प्रणतिततिः विनिवेदयामि। पुनश्च पूर्णचन्द्र उपाध्याय महोदयाः अस्माभिः सह संयोजिताः सन्ति। सावित्री सत्पथी महोदयाः मातृकल्पाः ताः अत्र अस्माभिः संयोजिताः सन्ति, तासां चरणकमलयोः नतिततिः विनिवेदयामि। एतदतिरिक्तम् अस्माकं शोधछात्रः सुब्रत सर्कार अत्र उपस्थितो अस्ति। पुनश्च भवन्तः जानन्ति अस्माकं समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गिनः, ते इदानीं कार्यव्यस्ताः रेल यानेन आगच्छन्ति इदानीं कोलकाता नगरीं प्रति दिल्लीतः। ते रेलयान मध्ये उषित्वा एव कार्यक्रमं चालितवन्तः इति हेतोः ते धन्यवादार्हः। तेषां धन्यवाद ज्ञापनेन तेषाम् अहं न्यूनीकर्तुं न इच्छामि, यतोहि तेषां प्रचेष्टया एव अयं कार्यक्रमः प्रचलति। भारतवर्षे के संस्कृत विद्वांसः सन्ति, कस्मिन् विषये ते कार्यं कुर्वन्ति, कदाचित् दक्षिणभारतं, कदाचित् उत्तरभारतं, कदाचित् पूर्वभारतं, कदाचित् पश्चिमभारतं गत्वा ते विद्युषः अन्विष्य ते अत्र आगत्य ते तान् आनीय अत्र कार्यक्रमं चालयन्ति इति हेतुः तेषां कृते अपि व्यासश्री परिवार पक्षतः साधुवादं धन्यवादं विनिवेदयामि। पुनः आगामिनि भानुवासरे यदि काचित् सूचना वर्तते तर्हि इदानीम् अनुरुध्यन्ते अस्माकम् आचार्याः समन्वयकाः महोदयाः कृपया उपस्थापयन्तु इति। पार्वती धन्यवादाः। अतीव सुन्दरमेव। नारायण महोदय अपि वदन्ति वा? वदन्तु। ओटूर् उण्णि नम्बूरिपाड्, he was a disciple of Swami Nirmalananda. ओके। स्वामी निर्मलानंद। तुलसी महाराज, Swami Nirmalananda, and a direct disciple of Sri Ramakrishna. श्रीराम। अतएव समीचीना सूचना। अत्र गवेषकाः सन्ति, ते गवेषकाणां कृते सूचना अत्र प्रदीयते। अनन्तरस्य विषय इमे अपि नारायण महोदयाः प्रायः बुद्धेश्वर महाभागाय च मम प्रणामः। तेषां परिवारस्य जनाः प्रायः अस्माकं नारायण नमोदरी महोदयाः अस्तु तर्हि कार्यक्रमस्य अग्रे सारणम् इदानीं भविष्यति। अहं तु इच्छामि केरलदेशे ये कवयः इदानीमपि रचयन्ति तेषाम् एकां सूचीं प्रस्तुय अत्र उपस्थापयन्तु पार्वती महोदया।
प्रवर्तने पर्याये निश्चयेन केरलदेशे समयः भविष्यति। बहवः कवयः इदानीमपि मुख्यधारायां न समागताः। तत्र पुण्यश्शेरिनम्बिमहाभागाः एवं मीमांसा दार्शनिकाः बहवः नीलकण्ठसोमयाजिमहाभागाः एतादृशप्रभृतयः बहवो कवयः शास्त्रकोविदश्च आसन्। अधुनापि आधुनिकेऽपि काले केपि नारायणपिषारडिमहाभागाः एतादृश महाकवयः आसन्। तेषां सम्यक् एवं किमपि अस्ति वा जे संस्कृतसाहित्यं प्रति केरलस्य अवदानं ग्रन्थविशेषः अस्ति प्रायः अस्ति तत्रापि गत्वा अस्माकं गवेषकाः ज्ञातुं पारयिष्यन्ति। तथापि इदानीं ये रवाचिनः कवयः सन्ति येषां तु सूची न दृश्यते तत्र भवत्यः यदि प्रवर्तने पर्याये कदाचित् तासां सूचीं निर्माय अत्रैव उपस्थापयिष्यन्ति तर्हि वयं कृतकृत्याः भविष्यामः। भारतमातुः कृते संस्कृतमातुः कृते एव प्रकृतं स्तवनं स्यात्। अस्तु तर्हि आम् अस्तु तर्हि अनेनैव प्रकारेण अस्माकं कार्यक्रमः प्रचलिष्यति। अहम् अनुरुन्धे इदानीं गतिकृष्णमहोदयाः अत्र सन्ति ते तु शान्तिमन्त्रम् उपस्थापयन्तु। हरि ओम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम स्वस्ति प्रजाभ्यः परिपालयन्तम् न्यायेन मार्गेण महिषम् गोब्राह्मणेभ्यः शुभमस्तु नित्यम्। लोकाः समस्ता सुखिनो भवन्तु। ओम देहु शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ओम शान्तिः शान्तिः शान्तिः। धन्यवाद महोदय। नमो नमः। आम् सर्वे अनम्यूट कुर्वन्तु विश्वकल्याणार्थमेव प्रार्थनां करिष्यामः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। धन्यवादाः।